ଆଜ୍ଞା ଜୟ ଜଗନ୍ନାଥ। ହରି ବୋଲ ହରି ହରି ବୋଲ ହରି ହରି ବୋଲ ହରି ବୋଲ ହରି ହରି ବୋଲ ହରି ହରି ବୋଲ बाहुभ्यां पोस्नो हस्ताभ्यां आदोरे नार्यसीदामहग्नोरखियाशो ग्रीवा अपि कृन्तामि यवोऽसि यवो यास्मद्वेषो यवयाराति आन्तर्च्याय च वा प्रोतिव्ययत्वा सुन्दन्ता केणीराशसु वा वेदादेभ्यः देवामगरेण स्पोर्को व्रताने पस्पसे हरि बोल हरि हरि बोल हरि हरि बोल तद्विषणो परमं पदगुः सदा पश्यन्ति शोरयाः दिवीवाजख्योरातम् यञ्जार प्राथमं मनस्तदवाय सवेता धियाः अजन्यज्योतिर्नीचाय पृथिव्या अधिया भारत युक्ते नामानसा वयं देवस्यः सवितुस्तवे स्वर्गेयाय शक्या दुःख्वा यः सवेता देवाञ्चर्यतो धिया दिवम् बृहज्योञ्जाते धिय देवस्यः सवे भर्विश्लोक एतो पथ्येव शोरेः शृण्वन्तो विषुवे